नमस्ते मित्राणि शुभसन्ध्या। OSSTT विंशति एकविंशतिवर्षस्य ये विद्यार्थिनः सन्ति तेषां कृते सत्रमिदम् अत्यन्तं महत्त्वपूर्णम् अस्ति। सत्रेऽस्मिन् वयं केचन परीक्षा उपयोगी प्रश्नानां विषये अत्र चर्चां कुर्मः। अत्यन्तं महत्त्वपूर्णप्रश्नाः सन्ति, प्रायतः सम्भविताः अपि सन्ति परीक्षासु आगमनाय। पूर्वमपि एवं प्रकारेण वयं पञ्च अभ्यासपत्राणाम् अपि अभ्यासं कृतवन्तः। अस्मिन् पर्याये वयम् इतोपि केचन नूतनप्रश्नानाम् अत्र अभ्यासं कुर्मः एव। भवन्तः भौतिकरूपेण अपि एतस्य प्रश्नानाम् अपि मूल्याङ्कनं कर्तुम् अर्हन्ति। तदर्थं लिङ्क् डिस्क्रिप्षन् मध्ये अपि अस्ति। प्रतिदिनं वयं मॉक टेस्ट् कुर्मः, तत्र भवन्तः भागं ग्रहीतुम् अर्हन्ति। डिस्क्रिप्षन् मध्ये लिङ्क् अस्ति, तत्र गत्वा भवन्तः भागं ग्रहीतुम् अर्हन्ति एव। तर्हि प्रारम्भं कुर्मः। पश्यामः प्रथमं प्रश्नं। कुत्र शब्दविधः शब्दार्थयोः अभेदं सम्बन्धे स्वीकुर्वन्ति? कस्मिन् क्षेत्रे शब्दविधः पुनश्च शब्द अर्थयोः अभेदम् अर्थात् प्रभेदं सम्बन्धं स्वीकुर्वन्ति? अर्थविज्ञाने, पदविज्ञाने, वाक्यविज्ञाने, ध्वनिविज्ञाने। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। कस्मिन् क्षेत्रे तस्य प्रयोगः भवति? समीचीनम् उत्तरं ये जानन्ति ते कमेण्ट् बाक्स् मध्ये अपि उत्तरं लिखन्तु। स्वस्य मूल्याङ्कनमपि भवन्तः कर्तुम् अर्हन्ति। कुत्र शब्दविधः शब्द अर्थयोः अर्थात् शब्दानां विषये पुनश्च शब्दस्य अर्थानां विषये उल्लिखितः भवति इति प्रश्नः अस्ति। यदि सम्यक् उत्तरम् अत्र वदामः अत्र समीचीनम् उत्तरं भवति अर्थविज्ञाने इति। अर्थात् अर्थविज्ञाने शब्दस्य अर्थविषये तत्र उल्लिखितः भवति, पुनश्च शब्दयोः अर्थे एतयोः मध्ये अपि भिन्नतां ते अपि दर्शयन्ति। अतः सम्यक् उत्तरं भवति अर्थविज्ञाने इति। यतोहि पदविज्ञाने किं भवति? पदानां विषये उल्लिखितः भवति। वाक्यविज्ञाने वाक्यानां सन्दर्भे तत्र उल्लिखितः भवति। ध्वनिविज्ञाने उच्चारणविषये उल्लिखितः भवति। किन्तु अर्थविज्ञाने शब्दस्य अर्थ पुनश्च शब्दयोः मध्ये प्रभेदः इत्यादि विषये तत्र ज्ञानं भवति एव। परवर्ती प्रश्नं पश्यन्तु। लौकिकसंस्कृतं कस्मात् विकसितं? संस्कृतं जानीमः एव, वैदिकसंस्कृतम् अस्ति, लौकिकसंस्कृतम् अस्ति एव। अतः लौकिकसंस्कृतं कस्मात् विकसितं भवति? ग्रीक् भाषातः, पाली भाषातः, वैदिकसंस्कृतात्, प्राकृतसंस्कृतात्। समीचीनम् उत्तरं यदि वदामः वयं यत्र समीचीनम् उत्तरं भवति वैदिकसंस्कृतात्। वैदिकसंस्कृतात् एव लौकिकसंस्कृतस्य विकसितं भवति। यतोहि तस्य परमेव आगच्छति, वैदिकसंस्कृतात् परम् आगच्छति, अतः वैदिकसंस्कृतात् लौकिकसंस्कृतस्य विकसितं भवति। परवर्तीकाले पालीभाषा, प्राकृतभाषा एताः भाषा अपि सृष्टिः भवन्ति। समीचीनम् उत्तरम् अत्र भवति वैदिकसंस्कृतात् इति। परवर्ती प्रश्नं पश्यन्तु। तृतीयः प्रश्नः अस्ति। कुत्र स्वरयन्त्रस्य मुखस्य च उपयोगात् परिश्रमः अधिकः भवति? अर्थात् कस्मिन् क्षेत्रे स्वरयन्त्रस्य मुखस्य च उपयोगात् अधिकः परिश्रमः भवति? लेखने, सस्वरपठने, श्रवणे, मौनपठने। अर्थात् स्वरयन्त्राणां विषये अत्र लिखितमस्ति, अर्थात् अत्र भाषणकौशलसन्दर्भे प्रश्नः वर्तते। अतः सम्यक् उत्तरम् अत्र यदि वयं पश्यामः प्रारम्भिकविकल्पान् पश्यन्तु। लेखने, सस्वरपठने, श्रवणे, मौनपठने। पश्यन्तु एतेषु कुत्र कुत्र अस्माकं स्वरयन्त्राणां प्रयोगः न भवति? लेखने स्वरयन्त्राणां प्रयोगः न भवति, अतः समीचीनमस्ति। श्रवणे अपि स्वरयन्त्राणां प्रयोगः न भवति, अतः एतदपि अशुद्धं भवति। मौनपठने अपि स्वरयन्त्राणां प्रयोगः न भवति, अतः एतदपि अशुद्धं भवति। यदि सम्यक् उत्तरं भवति तर्हि षष्वरपठने एव। षष्वरे पठने एव किं भवति? स्वरयन्त्राणाम् अधिकः प्रयोगः भवति, अतः तत्र अधिकः परिश्रमः अपि गच्छति। परवर्ती प्रश्नं पश्यन्तु। चतुर्थप्रश्नः। विद्यालयपत्रिका छात्राणां किं वर्धयति? विद्यालयपत्रिका इत्युक्ते विद्यालयस्य मेगाजिन् इति वक्तुं शक्नुमः। विद्यालयस्य मेगाजिन् छात्राणां कस्य कौशलस्य विकासं करोति? पठनकौशलस्य अथवा भाषणकौशलस्य, लेखनकौशलस्य, श्रवणकौशलस्य? अत्र किञ्चित् पुनः स्पष्टतां करोमि। पश्यन्तु, श्रवणकौशलं यदि वक्ता अस्ति चेत् तत्र श्रवणकौशलस्य विकासः भवति। परवर्तीक्षेत्रे यदि पठनकौशलं अथवा भाषणकौशलं यदि प्रतियोगिताः सन्ति चेत् तत्र भाषणकौशलस्य विकासः भवति। किन्तु तत्र पृच्छति छात्राणां कस्य गुणस्य विकसितं भवति? अत्र समीचीनम् उत्तरं भवति विद्यालयपत्रिकाद्वारा छात्राणां लेखनकौशलस्य विकासः भवति। किं वयं पश्यामः, ये छात्राः न लिखन्ति, येषां लेखने रुचिः अस्ति किन्तु अक्षराणि सुन्दराणि न भवन्ति,
ते अपि विद्यालयपत्रिकानिमित्तं यदा विद्यालयपक्षतः आगच्छति तदापि ते लिखन्ति। अतः वक्तुं शक्नुमः विद्यालयपत्रिकया लेखनकौशलस्य विकासः भवति इति। परवर्ती प्रश्नं पश्यन्तु। कस्यां पद्धत्यां शब्दसौन्दर्यस्य अर्थचमत्कारस्य रसानुभूतेश्च स्थानं नास्ति? कस्यां पद्धत्यां शब्दसौन्दर्य अर्थचमत्कारः पुनश्च रसानुभूते स्थानं नास्ति? पाठ्यपुस्तकपद्धति, अन्वयपद्धति, पुनश्च व्याकरण अनुवादपद्धति, प्रत्यक्षपद्धति। एतेषु कुत्र नाम एतेषु कस्मिन् पद्धत्यां शब्दसौन्दर्यस्य ज्ञानं वयं न प्राप्नुमः, अर्थस्यपि ज्ञानं तथा वयं प्राप्तुं न शक्नुमः, रसानुभूते अपि स्थानं नास्ति? सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। पाठ्यपुस्तकपद्धत्याम्, अन्वयपद्धत्यां, व्याकरण अनुवादपद्धत्यां, प्रत्यक्षपद्धत्यां। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। यदि सम्यक् उत्तरम् अत्र पश्यामः, व्याकरण अनुवादपद्धत्यां। व्याकरण अनुवादपद्धत्यां किं भवति? सर्वम् अनुवादं भवति एव। अतः तत्र शब्दस्य सौन्दर्यविषये ज्ञानं प्राप्तिः न भवति, अर्थस्य चमत्कारिताविषये अपि ज्ञानप्राप्तिः न भवति, रसानुभूतिविषये अपि ज्ञानप्राप्तिं न भवति। अतः समीचीनम् उत्तरं भवति व्याकरण अनुवादपद्धत्याम् इति। परवर्ती प्रश्नं पश्यन्तु। खण्डान्वयपद्धत्यां विशेषणानां ज्ञानाय कीदृशः प्रश्नः भवति? किञ्चित् सम्यक् रूपेण प्रश्नम् अवगच्छन्तु। कस्य ज्ञानाय नाम विशेषणपदस्य ज्ञाननिमित्तं कीदृशः प्रश्नः भवेत् एव। सामान्यरूपेण प्रश्नः कुत्रचित् कर्तृपदस्य ज्ञानाय, कर्मपदस्य ज्ञानाय, एवं प्रकारेण प्रश्नाः अपि भवन्ति। अत्र प्रश्नः अस्ति विशेषणपदस्य ज्ञानाय कीदृशः प्रश्नः समीचीनः? कः हसति, कुत्र अस्ति, किं करोति, कीदृशः बालकः। अतः विशेषणस्य ज्ञानाय प्रारम्भिकसमये किस्य आवश्यकता भवति? विशेष्यपदस्य आवश्यकता भवति। अतः प्रश्नेषु यत्र विशेष्यपदे यत्र अस्ति तत्र एव किं विशेषणस्य आगमः भविष्यति। अतः समीचीनम् उत्तरम् अत्र भवति कीदृशः बालकः। कीदृशबालके पश्यन्तु, बालकः अत्र विशेष्यपदम् अस्ति, अतः ततः पूर्वमेव विशेषणस्य योजनीयं। कीदृशबालकः? उत्तमः बालकः, कृष्णकायः बालकः, दुष्टः बालकः, एवं प्रकारेण उत्तराणि भवितुम् अर्हन्ति। अतः समीचीनम् उत्तरम् अत्र कीदृशः बालकः भवति। परवर्ती प्रश्नं पश्यामः। कदा गद्यशिक्षणस्य समीचीनं भवति? कथं समीचीनं भवेत्? भवति नास्ति, भवेत्। वाक्यशिक्षणविधीनां परित्यज्य अन्वितिं शिक्षणविधानं स्वीक्रियते चेत्, अन्वितिशिक्षणविधानं परित्यज्य वाक्यशिक्षणविधानं स्वीक्रियते चेत्, एकैकं वाक्यं स्वीकृत्य बोधयेत् चेत्, वाक्यशिक्षणविधानेन बोधयेत् चेत्। अतः प्रश्नः अस्ति गद्यशिक्षणाय समीचीनक्रमः कः इति प्रश्नः वर्तते एव। पश्यन्तु, प्रथमविकल्पे वाक्यशिक्षणविधीनां परित्यज्य अन्वितिशिक्षणं। पश्यन्तु, गद्ये अस्ति, गद्यशिक्षणे वाक्यानां यदि महत्त्वं यदि वयं न दद्मः, वाक्यानाम् अर्थं यदि वयं न वदामः, अन्वितिः तु पद्यशिक्षणं भवति। अतः प्रथमप्रश्नं न भवति एव, एवमेव परित्यजतु एव। यतो अन्वितिशिक्षणं तु कुत्र प्रचलति? पद्यशिक्षणे प्रचलति। अतः अत्र समीचीनं न भवति। अन्वितिशिक्षणं परित्यज्य वाक्यशिक्षणविधीनां स्वीक्रियते। गद्ये सोपाने वाक्यशिक्षणमेव चलति, अन्वेष्य प्रश्नः एव न आगच्छति। एकैकं वाक्यं स्वीक्रियते बोधयते चेत्, अथवा वाक्यशिक्षणविधानेन बोधयते चेत् समीचीनविकल्पं भवति वाक्यशिक्षणविधानेन बोधयते चेत्। अर्थात् वाक्यशिक्षणविधिं यदि आचरामः वयं, तेन एव किञ्चित् सरलरूपेण छात्राणाम् अवगमनं भवति। अतः सम्यक् विकल्पः भवति चतुर्थविकल्पः। परवर्ती प्रश्नं पश्यन्तु। खण्डान्वयपद्धत्यां प्रश्नाः कीदृशाः भवन्ति? खण्डान्वयपद्धत्यां ये प्रश्नाः सन्ति ते प्रश्नाः कीदृशाः भवन्ति? व्याकरणाधारिताः सन्ति, साहित्याधारिताः सन्ति, विश्लेषणात्मिकाः सन्ति, उपयुक्तेषु किमपि न। समीचीनं विकल्पं ये जानन्ति उत्तरं जानन्ति वक्तुम् अर्हन्ति एव। खण्डान्वयपद्धत्यां प्रश्नाः कीदृशाः भवन्ति? खण्डान्वयपद्धत्यां यदि वयं पश्यामः, तत्र प्रश्नाः साहित्याधारिताः भवन्ति। दण्डान्वयपद्धत्यां किं भवति? व्याकरणाधारिताः प्रश्नाः भवन्ति। किन्तु खण्डान्वयपद्धत्यां ये प्रश्नाः भवन्ति ते साहित्याधारिताः भवन्ति। विश्लेषणात्मिक अथवा उपयुक्तेषु किमपि न अत्र असमीचीनं वर्तते। समीचीनम् उत्तरमस्ति खण्डान्वयपद्धत्यां प्रश्नाः साहित्याधारिताः एव सर्वदा वर्तन्ते। अन्वयपद्धतिसन्दर्भात् अस्ति। अन्वयपद्धति द्विविधं, खण्डान्वयं, दण्डान्वयं। दण्डान्वयपद्धति व्याकरणाधारिता, खण्डान्वयपद्धति साहित्याधारिता।
परवर्ती प्रश्नं प्रति गच्छामः। नवमः प्रश्नः अस्ति, परीक्षा केवलं प्रमाणपत्रस्वीकरणाय मुख्यमेव, ज्ञानार्जनविषये तु गौणमेव। एतादृशी प्रश्नः कस्मिन् स्थाने भवति चेत् एवं विकल्पम् अथवा एवं परिभाषा आगच्छति। अर्थात् मौखिकप्रश्नाः यदि सर्वे भवन्ति, सर्वे प्रश्नाः यदि वस्तुनिष्ठाः भवन्ति चेत्, अथवा निबन्धरूपाः प्रश्नाः यदि सर्वे भवन्ति, अथवा एतेषु किमपि न, समीचीनम् उत्तरं ये जानन्ति ते वक्तुम् अर्हन्ति एव। परीक्षा केवलं प्रमाणपत्राय भवति, मुख्यं न तु ज्ञानार्जनाय। यदि सर्वे प्रश्नाः निबन्धात्मकाः भवन्ति, सर्वे प्रश्नाः यदि निबन्धात्मकाः भवन्ति, तत्र ज्ञानार्जनाय एव किमपि न भवति, केवलं प्रमाणपत्राय एव भवति। परवर्ती प्रश्नम् इदानीं पश्यामः। दशमः प्रश्नः अस्ति, कस्मिन् भाषाविज्ञाने भाषायां प्रयुक्तानां सर्वेषां तत्त्वानां पारस्परिके विशिष्टे सन्दर्भे अध्ययनं क्रियते? प्रायोगिकभाषाविज्ञाने, संरचनात्मकभाषाविज्ञाने, वर्णात्मकभाषाविज्ञाने, तुलनात्मकभाषाविज्ञाने। कस्मिन् भाषाविज्ञाने भाषायाः प्रयुक्तानां सर्वेषां तत्त्वानां विषये किं भवति, चर्चा भवति। सम्यक् उत्तरम् इति पश्यामः। अत्र संरचनात्मकभाषाविज्ञाने भाषायां प्रयुक्तानां सर्वेषां तत्त्वानां पारस्परिकसन्दर्भे चर्चा अथवा अध्ययनं भवति एव। सम्यक् उत्तरम् अत्र भवति संरचनात्मकभाषाविज्ञाने। परवर्ती प्रश्नं पश्यन्तु। गद्यशिक्षणस्य लक्ष्यम् अस्ति भाषाज्ञानसम्पादनं, किन्तु कविताशिक्षणस्य प्रधानं लक्ष्यं किम्? अर्थात् गद्यशिक्षणस्य लक्ष्यमस्ति भाषाज्ञानसम्पादनं। प्रश्नः कदाचित् भवितुम् अर्हति, गद्यशिक्षणस्य मुख्यं लक्ष्यं किम् अस्ति? अर्थात् तत्र भाषाज्ञानसम्पादनं। तथा पद्यशिक्षण अथवा कविताशिक्षणस्य प्रधानं लक्ष्यं किम्? साहित्यं सम्पादनं, मनसि अभिरुचि उत्पादनं, रसस्वादनम् अथवा भाषासामर्थ्यसम्पादनं। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र समीचीनम् उत्तरं भवति रसस्वादसम्पादनं। कविता अथवा पद्यशिक्षणस्य लक्ष्यमेव एतद् भवति, रसस्वाद उत्पादनं। परवर्ती प्रश्नं प्रति गच्छामः। वाक्यं रसात्मकं काव्यम् अत्र अधस्तनेषु किं भवति? लक्षणम् अनुलक्ष्यस्य प्रकल्पनं, लक्ष्यम् अनुलक्षणस्य प्रकल्पनं, एकत् एव लक्षणं लक्ष्य प्रकल्पनं, अत्र लक्ष्यलक्षणं नास्ति। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्यन्तं महत्त्वपूर्णः प्रश्नः वर्तते। वाक्यं रसं काव्यम् अत्र अधस्तनेषु किं भवति इति प्रश्नः भवति एव। किञ्चित् अवगच्छन्तु एव कीदृशः प्रश्नः अस्ति। वाक्यं रसात्मकं काव्यं, काव्यपाठनात् पूर्वम् अत्र किं करोति, वाक्यानां महत्त्वं स दर्शयति। एवं प्रकारेण वाक्यानि सन्ति, एवं अलङ्कारेषु सन्ति, छन्देषु सन्ति, एवं प्रकारेण स केवलं वाक्यानां प्रदर्शनं करोति, काव्यं प्रति न गच्छति। अर्थात् एतद् भवति आरोहपद्धत्याः एव सोपानमेव। अतः सम्यक् उत्तरं किं भवति, लक्ष्यम् अर्थात् नियमम् अनुकरणं कृत्वा लक्षणानि अर्थात् उदाहरणानि स स्थापयति। अतः समीचीनम् उत्तरम् अत्र भवति द्वितीयविकल्पः बि, लक्ष्यम् अनुलक्षणस्य प्रकल्पनम्। अर्थात् नियमं प्रदर्श्य, नियमं दृष्ट्वा कस्य प्रयोगः भवति, उदाहरणानां प्रयोगः भवति। अतः सम्यक् उत्तरम् अत्र भवति लक्ष्यम् अनुलक्षणस्य प्रकल्पनम् इति। लक्ष्यस्य प्रकल्पनम् इत्युक्ते उदाहरणानां दृष्ट्वा नियमस्य निर्धारणं तदेव भवति। किन्तु अत्र सम्यक् उत्तरं भवति लक्ष्यम् अनुलक्षणस्य प्रकल्पनम्। परवर्ती प्रश्नं प्रति गच्छामः। खण्डान्वयपद्धत्यां क्रियाणां ज्ञानाय अधस्तनेषु कः प्रश्नः समीचीनः? पुनः खण्डान्वयपद्धतितः एव प्रश्नः अस्ति। किञ्चित् सामान्यरूपेण खण्डान्वयपद्धतिविषये वदामि। खण्डान्वयपद्धति अङ्गः भवति अन्वयपद्धत्याः। अन्वयपद्धतिः द्विविधं भवति, दण्डान्वय, खण्डान्वय। दण्डान्वयपद्धतिद्वारा साहित्यज्ञानं भवति, व्याकरणज्ञानं भवति, किन्तु खण्डान्वयपद्धतिद्वारा साहित्यविषयकज्ञानं प्राप्तं भवति। अत्र प्रश्नोत्तरमाध्यमेनैव पद्धतिः सा चलति। अतः अत्र प्रश्नः अस्ति क्रियाणां ज्ञानाय कः प्रश्नः समीचीनः? कुतः आगच्छति, किमर्थं गच्छति, कः करोति, किं करोति, एवं प्रकारेण चत्वारः विकल्पाः सन्ति। समीचीनं विकल्पं ये जानन्ति वक्तुम् अर्हन्ति। किं समीचीनं विकल्पः भवितुम् अर्हति? अत्र समीचीनं विकल्पं भवति किं करोति। अत्र उत्तरम् आगच्छति सः कार्यं करोति, अथवा भोजनं करोति, अथवा पठनं करोति। अनेन उत्तरम् अत्र क्रियाणाम् अर्थः क्रियापदस्य ज्ञानाय। तदनन्तरं सम्यक् एव अनन्तरं सः पठनं करोति, अनन्तरं करोति इति धातुः प्रयोगं न भवति, केवलं
पठति इति ज्ञानं वयं प्राप्तुं शक्नुमः। कः करोति इत्युक्ते कर्तृपदस्य यदि ज्ञानाय आवश्यकं भवति चेत् कः करोति इति भवति, किन्तु क्रियापदस्य ज्ञानाय किं करोति एव शुद्धम् उत्तरं भवति। परवर्ती प्रश्नं प्रति गच्छामः। संस्कृतभाषा अस्ति विश्लेषणात्मिक, अन्वेषणात्मिक, संश्लेषणात्मिक, उपयुक्तेषु किमपि न। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। संस्कृतभाषा एका कीदृशी भाषा अस्ति? अत्र सम्यक् उत्तरं भवति। संस्कृतभाषा संश्लेषणात्मिका भाषा वर्तते। सम्यक् उत्तरं संश्लेषणात्मिका इति भवति। परवर्ती प्रश्नं प्रति गच्छामः। सम्पूर्णपाठस्य सारांशः पुनरावृत्ति शब्दार्थविवेचनं च यस्मिन् सोपाने भवति तत् किं भवति? यत्र सम्पूर्णपाठस्य सारांशकथनं भवति, पुनरावृत्तिप्रश्नाः भवन्ति, तादृशं सोपानं किम् अस्ति इति पृच्छति एव। प्रत्यक्षपद्धतिसन्दर्भात् एव प्रश्नः अस्ति इति वक्तुं शक्नुमः एव। प्रस्तुतीकरणं, सामान्यीकरणं, प्रस्तावना, पुनश्च प्रयोगः अथवा अनुप्रयोगः इति। समीचीनविकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र समीचीनम् उत्तरं भवति प्रयोगः अथवा अनुप्रयोगः। यतोहि प्रस्तावनाकौशले किं भवति, पूर्वज्ञानेन सह एव किञ्चित् सामान्यज्ञानं पूर्वज्ञानेन सह एव संश्लिष्टः भवति, अतः प्रस्तावनां तु न भवति एव। द्वितीय अस्ति सामान्यीकरणं, परवर्ती ततः पूर्वं प्रथमे अस्ति प्रस्तुतीकरणं। प्रस्तुति अर्थात् कक्षा साजसज्जा, तत्रापि पुनरावृत्तिप्रश्नाः न भवन्ति, अतः अत्र समीचीनं विकल्पः अस्ति प्रयोगः अथवा अनुप्रयोगः इति। परवर्ती प्रश्नं पश्यन्तु। कदा पूर्णपाठ्यक्रमस्य अध्ययनस्य आवश्यकता नास्ति? निबन्धात्मकप्रश्नाः सर्वे भवन्ति चेत्, वस्तुनिष्ठप्रश्नाः सर्वे भवन्ति चेत्, मौखिकप्रश्नाः सर्वे भवन्ति चेत्, उपयुक्तेषु किमपि न। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। कदा सम्पूर्णपाठ्यक्रमस्य अध्ययनस्य आवश्यकता नास्ति? यदि सर्वे प्रश्नाः किं भवन्ति, निबन्धयुक्ताः भवन्ति, तर्हि सम्पूर्णपाठ्यक्रमस्य अध्ययनस्य आवश्यकता नास्ति एव। प्रायतः उच्चस्तरेषु वयं पश्यामः किं भवति, MA BA अथवा शिक्षाशास्त्री मध्ये केपि छात्राः पठितवन्तः, तत्र ते द्रष्टुं पारयन्ति यत्र किं भवति, छात्राः भवन्ति सम्पूर्णपाठ्यक्रमस्य पठनं न कुर्वन्ति। पश्यन्ति विगतवर्षे कस्मात् अन्वितः प्रश्नाः आसन् एव, तदनुगुणं तद् भागं ते परित्यज्य अन्यान् प्रश्नान् एव अवलोकयन्ति। यतोहि सः प्रश्नः गतवर्षे आसीत्, ऐषः न आगमिष्यति, तथैव सर्वे कुर्वन्ति। अतः सम्पूर्णपाठ्यक्रमस्य अध्ययनस्य कस्मिन् समये आवश्यकता न भवति, यदि सर्वे प्रश्नाः यदि निबन्धयुक्ताः भवन्ति चेत्। सम्यक् उत्तरम् अत्र भवति प्रथमविकल्पः एव। परवर्ती प्रश्नं पश्यन्तु। निबन्धरूपप्रश्नाः प्रतिशतम् अङ्कानां कृते परिमिताः। 80, 50, 70, 40। NCERT मध्ये अपि एतस्मिन् विषये स्पष्टतां कृतवन्तः। NCERT निबन्धरूपप्रश्नाः प्रतिशतम् अङ्कानां कृते परिमिताः। अत्र समीचीनम् उत्तरं भवति 50 एव। यदि प्रश्नपत्र 100 अङ्कानाम् अस्ति तर्हि 50 अङ्कानां प्रश्नः निबन्धात्मकः भवेत्, 50 अङ्कानां प्रश्नः वस्तुनिष्ठः भवेत्। एवं प्रकारेण तत्र नियमाः सन्ति, अतः समीचीनं विकल्पः भवति अत्र 50 इति तृतीयविकल्पः एव। परवर्ती प्रश्नं पश्यन्तु। शलाकापरीक्षा एका मौखिकपरीक्षा अस्ति। अत्र शलाकाशब्दः कं सूचयति? लघुकाष्ठखण्डं, गृहं, कलमं, पुस्तकं। परीक्षाणां सन्दर्भे एव अस्ति। परीक्षणम् अस्माकं द्विविधं भवति। एकमस्ति लिखितपरीक्षा, अन्य एका भवति मौखिकपरीक्षा। मौखिकपरीक्षायाः एव एषः अंशः भवति। मौखिकपरीक्षा अपि द्विविधा भवति एव। एका अस्ति शलाकापरीक्षा, अन्य एका भवति साक्षात्कारः इति। शलाकापरीक्षा कथं चलति? एकः अवधानकः अर्थात् एकः शिक्षकः भवति अथवा शिक्षकत्रयम् उपविशन्ति, तेषां पुरतः छात्रः उपविशति, ते एकं लघुकाष्ठखण्डं स्वीकुर्वन्ति, तदेव भवति शलाका। तदेव पुस्तकमध्ये स्थापयन्ति, तस्मात् एव यत्र एव शलाका भवति तस्मात् एव ते प्रश्नान् पृच्छन्ति, अथवा तमेव वाक्यं वदन्ति, सम्पूर्णं पृष्ठमेव श्रावयितुं वदन्ति। अतः सा पद्धतिः भवति शलाकापरीक्षा। शलाकापरीक्षा एका मौखिकपरीक्षा अस्ति। अत्र शलाकाशब्दः एकं लघुकाष्ठखण्डमेव सूचयति। इदानीम् एषा परीक्षा प्रायतः तु बहुषु स्थानेषु न प्रचलति। परवर्ती प्रश्नं पश्यन्तु। अधस्तनेषु कः वस्तुनिष्ठपरीक्षायाः दोषः भवति? वस्तुनिष्ठपरीक्षायाः दोषः एतेषु कः एव? छात्राः परीक्षार्थं सन्नद्धाः भवन्ति न तु ज्ञानार्जनाय,
परवर्ती विकल्पः अस्ति सर्जनात्मकशक्ति लुप्ता भवेत्, प्राप्ताङ्कः योग्यतापूर्वकं न भवेयुः, अङ्कप्राप्त्यर्थं कण्ठस्थीकरणाय एव प्रोत्साहः प्रदीयते। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र समीचीनम् उत्तरं किं भवति? अत्र समीचीनम् उत्तरं भवति सर्जनाशक्तिः लुप्ता भवेत्। अन्ये सर्वे विकल्पाः सम्यक् सन्ति। छात्रपरीक्षार्थं सिद्धतां कुर्वन्ति, सत्यमेव। पुनश्च किन्तु सर्जनात्मकशक्तिः विलुप्ता भवति। तत्र उत्तराणि पूर्वमेव निर्धारितानि भवन्ति, तत्र केवलम् अस्माकं चयनं करणीयं भवति। अतः अस्माकं लेखनकौशल्यस्य तत्र सम्पूर्णरूपेण नष्टः भवति। अतः सर्जनात्मकशक्तेः अर्थात् रचनात्मककौशलस्य अत्र नष्टं भवति। परवर्ती प्रश्नं पश्यन्तु। शिक्षणस्य केन्द्रबिन्दुः अस्ति उद्देश्यं, महत्त्वं, पाठ्यपुस्तकं, पाठ्यक्रमः इति। अस्माकं शिक्षणस्य केन्द्रबिन्दुः कः भवति इति प्रश्नः वर्तते। अत्र समीचीनम् उत्तरं यदि पश्यामः, अत्र समीचीनम् उत्तरं भवति पाठ्यपुस्तकं। पाठ्यक्रमस्य अंशः अस्ति एव पाठ्यपुस्तकम्। अतः सम्यक् उत्तरम् अत्र भवति पाठ्यपुस्तकम् इति। परवर्ती प्रश्नं पश्यन्तु। विद्यालये शिक्षकात् शिशुगीतानि, अभिनयगीतानि, विभिन्नाः कथाः, श्लोकाः छात्राणां डेस् ज्ञानं वर्धयति। विद्यालये यदा शिक्षकः किं करोति, छात्रः शिशुगीतानि, अभिनयगीतानि, विभिन्नकथाः, श्लोकाः श्रुत्वा तस्य कीदृशं ज्ञानं वर्धनं भवति? पठनं, श्रवणं, भाषणं, लेखनं। यदि समीचीनं विकल्पम् अत्र यदि चयनं कुर्मः, अत्र समीचीनं विकल्पः भवति शिशुगीतानि, अभिनयगीतानि, विभिन्नकथाः, श्लोकानां श्रवणेन छात्राणां श्रवणकौशलस्य विकासः भवति। ते एतत् सर्वं श्रुत्वा शिशुगीतानि स्वरेण सह शृण्वन्ति। शिक्षकः स्वरेण सह गायति, ते स्वरेण सह शृण्वन्ति। शिक्षकः कथाः श्रावयति, छात्राः शृण्वन्ति। अतः अनेन प्रकारेण तेषां श्रवणकौशलस्य एव विकासः भवति। परवर्ती प्रश्नं पश्यन्तु। विदेशीयभाषाणाम् अध्यापनाय कुत्र व्याकरण अनुवादपद्धतिः समुद्धृता? प्रश्नः अस्ति व्याकरण अनुवादपद्धति सन्दर्भात् एव कस्मिन् स्थाने अथवा कस्मिन् देशे प्रारम्भिकसमये व्याकरण अनुवादपद्धत्याः उन्नतिं भवति? यूरोपदेशेषु, अमेरिकायां, भारते, उत्कले। एतस्य भारतवर्षे अपरनाम भवति भण्डारकरपद्धति। व्याकरण अनुवादपद्धत्या अन्यनाम अस्ति भण्डारकरपद्धति। किन्तु एतस्य सृष्टिः कस्मात् प्रदेशात् भवति? एतस्य उन्नतिः कस्मिन् प्रदेशे भवति? यदि सम्यक् उत्तरम् अत्र पश्यामः, अत्र यूरोपीयदेशेषु प्रारम्भिकसमये एतद् सर्वं यूरोपीयदेशेषु अधिकाधिकप्रचलनम् अभवत्। यूरोपीयदेशेषु विदेशीभाषाणाम् अध्यापनाय व्याकरण अनुवादपद्धत्याः तत्र प्रयोगं कृतवन्तः एव। समीचीनम् उत्तरम् अत्र भवति यूरोपीयदेशेषु इति। परवर्ती प्रश्नं पश्यन्तु। खण्डान्वयपद्धत्यां कर्तृसम्बन्धान् पदान् अन्वेषणाय कः प्रश्नः समीचीनः अस्ति? अत्र पश्यन्तु। कर्तृपदस्य ज्ञानाय इदानीं पर्यन्तं वयं दृष्टवन्तः विशेषणस्य ज्ञानाय, क्रियापदस्य ज्ञानाय। इदानीम् अस्ति कर्तृपदस्य ज्ञानाय कः प्रश्नः समीचीनः अस्ति? कः पठति, किं पठति, कुत्र पठति, कदा गमिष्यति? एवं प्रकारेण चत्वारः विकल्पाः सन्ति एव। अर्थात् कर्तृपदस्य ज्ञानाय कः विकल्पः समीचीनः? प्रश्न यत्र कर्तृपदयुक्तं भवति, प्रथमव्यक्तियुक्तं भवति। अत्र सम्यक् उत्तरं भवति कः पठति इति। कः पठति एव अत्र समीचीनं विकल्पः भवति। परवर्ती प्रश्नं प्रति गच्छामः। तत्सत्त्वे तत्सत्त्वं प्रश्नः अस्ति। तत्सत्त्वे तत्सत्त्वं, सत्त्वासत्त्वम्, अन्वयः, तत्सत्त्वासत्त्वम् एतेषु किमपि न। एतद् वाक्यम् अस्ति, एतद् किम् अस्ति इति प्रश्नः भवति एव। तत्सत्त्वे तत्सत्त्वम् एतद् किं भवति? समीचीनविकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र समीचीनविकल्पः भवति अन्वयः इति। एतद् किम् अस्ति? वाक्यस्य अन्वयः एतद् वर्तते। परवर्ती प्रश्नं पश्यन्तु। कविभिः काव्यस्य परिभाषा लक्षणानि च उक्तानि, अधस्तनेषु असमीचीनं निरूपयत। प्रारम्भिकसमये कवि किं करोति? परिभाषा लक्षणानि वदति, अर्थात् नियमं वदति एव। परवर्ती लक्षण अतः एतेषु अधस्तनेषु कः समीचीनक्रमः? वाक्यं रसात्मकं काव्यं, रीतिरात्मककाव्यस्य, अपादपदसन्ताता काव्यम्, आख्यायिका कथा, रमणीयाश्च प्रातिपादिकशब्दकाव्यं काव्यं। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र सम्यक् उत्तरं भवति। अत्र एते चत्वारः विकल्पाः ये सन्ति ते गद्यसन्दर्भात् एव एकमपि नास्ति। एतद् सी विकल्पः एव वर्तते। अपादपदसन्तानः काव्यम्, आख्यायिका कथा, एतद् गद्यसन्दर्भे वर्तते। अन्ये सर्वे पद्यसन्दर्भात् एव अस्ति। अत्र समीचीनम् उत्तरं भवति वाक्यं रसात्मकं काव्यम् इति।
परवर्ती प्रश्नं पश्यन्तु। षड्विंशति प्रश्नः। कस्मिन् विज्ञाने योग्यता आकाङ्क्षा आसक्तीनां क इत्यस्य अत्र लोपः अभवत्। आसक्तीनां निरूपणं क्रियते। ध्वनिविज्ञाने, वाक्यविज्ञाने, पदविज्ञाने, अर्थविज्ञाने। कस्मिन् क्षेत्रे योग्यता आकाङ्क्षा आसक्तीनां निरूपणं भवति। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र समीचीनम् उत्तरं भवति अर्थविज्ञाने इति। अर्थात् योग्यता आकाङ्क्षा आसक्ति इत्यादीनां निरूपणं कस्मिन् क्षेत्रे भवति, अर्थात् क्षम्यताम्, अत्र सम्यक् उत्तरं भवति, सम्यक् उत्तरं भवति अत्र अर्थविज्ञाने एव। परवर्ती प्रश्नं पश्यन्तु। केन विचाराणां ग्रहणं भवति? अधस्तनेषु ये कौशलानि सन्ति तेषु कौशलेषु कस्मिन् कौशले विचाराणां ग्रहणं भवति? पठनेन, पाठनं, लेखनं, लेखनेन लेखनं। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। विचाराणां ग्रहणं भवति। पठनेन पश्यन्तु विचार अभिव्यक्ति भवति एव। पाठयति यः स शिक्षकः भवति, स विचाराणां प्रदानं करोति, ग्रहणं न करोति। तथैव लेखनेन अपि प्रकाशनं भवति, अत्रापि ग्रहणं न भवति। परवर्ती समये अस्ति लेखनमपि विचारणम् अभिव्यक्ति करोति, किन्तु पठनेनैव विचारणं ग्रहणं भवति। किञ्चित् कन्फ्यूस् युक्त प्रश्नः अस्ति, सम्यक् रूपेण अवगच्छन् पश्यन्ति चेत् एतस्य समाधानं भवन्तः कर्तुम् अर्हन्ति। केन विचारणं ग्रहणं भवति? पठनेन अथवा पठनद्वारा एव विचारणं ग्रहणं भवति। व्याघ्री यथा हरेत् पुत्रान् द्रष्टाभ्यां न च ताडयेत् एतद् अनुसारं छात्राणां ज्ञानं वर्धते। अत्र सम्यक् विकल्पः भवति पठनम् एव। यथा व्याघ्री किं करोति, स्वपुत्रान् दन्ते संस्थाप्य नयति, किन्तु तेषां कृते कष्टमपि न भवति शावकानां कृते। तथैव अस्माकमपि ध्यानं भवेत्। यदा पठनकौशलस्य विकासं वयं कुर्मः तस्मिन् काले शब्दानां प्रयोगः तथा भवेत्, शब्दानाम् उच्चारणं तथा भवेत्, येन अशुद्धता न भवेत्। सम्यक् उत्तरं भवति पठनम् इति। परवर्ती प्रश्नः अस्ति। आकारेण सह इकारस्य मेलनेन एकारः आदेशः भवति। आ प्लस् इ ए इति उक्त्वा महा प्लस् इन्द्र महेन्द्रः इति शिक्षकः भवति। अत्र का पद्धति? अन्वयपद्धति, प्रत्यक्षपद्धति, आरोहपद्धति, अवरोहपद्धति। व्याकरणपाठने एव चलति एषा पद्धति। समीचीनं विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। सम्यक् उत्तरम् अत्र भवति अवरोहपद्धति। अवरोहपद्धत्यां प्रारम्भिकसमये नियमः, निरीक्षणम्, उदाहरणं, प्रयोगः अथवा मूल्याङ्कनम्। अतः प्रारम्भिकसमये नियमः आगच्छति, अतः अवरोहपद्धति। किन्तु यदि महेन्द्र इति वदति, तदनन्तरं यदि वदति आकारस्थः ईकारस्य मेलनं भवति, तत्र भवति आरोहपद्धति। अत्र समीचीनम् उत्तरं भवति अवरोहपद्धति। परवर्ती प्रश्नं पश्यन्तु। हर्बर्ट् महोदयेन पाठयोजना निर्माणेन पञ्चसोपानानि स्थिरीकृतानि। कः तस्य योजनायाः अन्तर्गतः न भवति? उद्देश्यलेखनं, प्रस्तावना प्रस्तुतीकरणं, तुलना अमृतीकरणं, सामान्यीकरणं च प्रयोगः अनुप्रयोगो च। पञ्चसोपानेषु यदि अत्र कः अपि नास्ति तर्हि सः भवति उद्देश्यलेखनम्। उद्देश्यलेखनाय स्वतन्त्रसोपानस्य निर्माणं न भवति, अतः अत्र समीचीनं विकल्पं भवति उद्देश्यलेखनम् इति। मित्राणि, एते एव केचन अत्यन्तपरीक्षोपयोगी महत्त्वपूर्णप्रश्नाः आसन्। आशां करोमि भवन्तः अपि एतस्य मूल्याङ्कनं सम्यक् रूपेण कृतवन्तः, अध्ययनं कृतवन्तः। भवन्तः कियत् अङ्कान् प्राप्तवन्तः कमेण्ट् बाक्स् मध्ये सूचयन्तु। पुनः मिलामः मित्राणि, तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरम्। धन्यवादः मित्राणि।